अथाष्टमोऽध्यायः। मैत्रेय उवाच सत्सेवनीयो बत पूर्ववंशो यल्लोकपालो भगवत्प्रधानः बभूवितेहाजितकीर्तिमालाम् पदे पदे नूतनयस्य भीक्ष्णम् सोऽहं नृणां क्षुल्लसुखाय दुःखम् महद्गतानां विरमाय तस्य प्रवर्तये भागवतं पुराणं यदाह साक्षात् भगवान् ऋषिभ्यः आसीनमुर्व्यां भगवन्तमाद्यं सङ्कर्षणं देवमकुण्ठसत्त्वं विवित्सवः तत्त्वमतः परस्य कुमारमुख्या मुनयोन्वपृच्छन् स्वमेव धिष्ण्यं बहुमानयन्तं यं वासुदेवाभिधम् आमनन्ति प्रत्यग्धृताक्षाम्बुजकोशमीशत् उन्मीलयतं विबुधोदयाय स्वर्धुन्युदार्द्रैः स्वजटाकलापैः उपस्पृशन्तश्चरणोपधानम् पद्मं यदर्चन्ति अहिराजकन्याः सप्रेम नानाबलिभिर्वरार्ताः मुहुर्गृणन्तो वचसानुराग स्खलत्पदेनास्य कृतानि तज्ञाः किरीटसाहस्रमणिप्रवेक प्रद्योतितोद्दामपणासहस्रम् प्रोक्तं किलैतत् भगवत्तमेन निवृत्तिधर्माभिरताय तेन सनत्कुमाराय स चाह पृष्टः साङ्ख्यायनायाङ्ग धृतव्रताय साङ्ख्यायनः पारमहंस्य मुख्यो विवक्षमाणो भगवद्विभूतिः जगादसोऽस्मद्गुरवेन्विताय पराशरायात बृहस्पतेश्च प्रोवाच मह्यं स दयालुरुक्तो मुनिः पुलस्त्येन पुराणमाद्यम् सोऽहं तवैतत् कथयामि वत्स श्रद्धाळवे नित्यमनुव्रताय उदाप्लुतं विश्वम् इदं तदासीत् यन्निद्रया मीलितदृङ्यमीलयत् अहीन्द्रतल्पे अधिशयन एकः कृतक्षणः स्वात्मरतौ निरीहः सोऽन्तः शरीरेऽर्पितभूतसूक्ष्मः कालात्मिकां शक्तिम् उदीरयाणः उवास तस्मिन् सलिले पदे स्वे यतानलो दारुणिरुद्धवीर्यः चतुर्युगानां च सहस्रमप्सु स्वपन् स्वयोदीरितया स्वशक्त्या कालाख्यया साधितकर्मतन्त्रो लोकानपीतान् ददृशे स्वदेहे तस्यार्थसूक्ष्माभिनिविष्टदृष्टेः अन्तर्गतोऽर्तो रजसा तनीयान् गुणेन कालानुगतेन विद्धः सूष्यंस्तदा विद्यत नाभिदेशात् स पद्मकोशः सहसोदतिष्ठत् कालेन कर्म प्रतिबोधनेन स्वरोचिषा तत्सलिलं विशालम् विद्योतयन् अर्क इवात्मयोनिः तल्लोकपद्मं सवुयेव विष्णुः प्राविविशत् सर्वगुणावभासम् तस्मिन् स्वयं वेदमयो विधाता स्वयंभुवं यं स्म वदन्ति सोऽभूत् तस्यां स चाम्भोरुहकर्णिकायाम् अवस्थितो लोकमपश्यमानः परिक्रमन् व्योम्नि विवृत्तनेत्रः चत्वारि लेवे अनुदिशं मुखानि
तस्माद्युगान्तश्वसनावगूर्न जलोर्मिचक्रात् सलिलाद्विरूढम् उपाश्रितः कञ्जमुलोकतत्त्वम् नात्मानमद्दाविदत् आदिदेवः क एष योऽसौ अहमब्जपृष्ठ एतत्कुतो वाब्जम् अनन्यदप्सु अस्ति ह्यधस्तादिह किञ्चनैतत् अधिष्ठितम् यत्र सतानुभाव्यम् स इत्थम् उद्वीक्ष्य तदब्जनाल नाडीभिरन्तर्जलमाविवेश नार्वागतः तत्करनालनाल नाभिम् विचिन्वन् तदविन्दताजः तमस्य पारे विदुरात्मसर्गम् विचिन्वतोऽभूत् सुमहांस्त्रिणेभिः यो देहभाजाम् वयमीरयाणः परीक्षिणोति आयुरजस्य हेतिः ततो निवृत्तो प्रतिलब्धकामः स्वधिष्ण्यम् आसाद्य पुनः स देवः शनैर्जितश्वासनिवृत्तचित्तो न्यषीदत् आरूढसमाधियोगः कालेन सोऽजः पुरुषायुषाभि प्रवृत्तयोगेन विरूढबोधः स्वयं तदन्तर्हृदयेव भातम् अपश्यत यन्न पूर्वम् मृणालगौरायतशेषभोग पर्यङ्क एकम् पुरुषं शयानम् फणातपत्रायुतमूर्धरत्न द्युबिर्हतध्वान्तयुगान्ततो ये प्रेक्षाम् क्षिपन्तम् हरितोपलाद्रेः सन्ध्याभ्रनीवेरुरुक्ममूर्ध्नः रत्नोदधारौषधिसौमनस्य वनस्रजो वेणुभुजाङ्घ्रिपाङ्ग्रेः आयामतो विस्तरतः स्वमान देहेन लोकत्रयसङ्ग्रहेण विचित्रदिव्याभरणाम् शुकानाम् कृतश्रियापाश्रित वेषदेहम् पुंसाम् स्वकामाय विविक्तमार्गैः अभ्यर्चताम् कामदुघाङ्घ्रिपद्मम् प्रदर्शयन्तम् कृपया नखेन्दु मयूखभिन्नाङ्गुलिचारुपत्रम् मुखेन लोकार्तिहरस्मितेन परिस्फुरत्कुण्डलमण्डितेन शोणायितेनाधरबिम्बभासा प्रत्यर्हयन्तम् सुनसेन शुभ्र्वा कदम्बकिञ्जल्कपिशङ्गवाससा स्वलङ्कृतम् मेखलया नितम्बे हारेण चानन्तधनेन वत्स श्रीवत्सवक्षस्थलवल्लभेन परार्ध्यकेयूरमणिप्रवेक पर्यस्तदोर्दण्डसहस्रशाकम् अव्यक्तमूलम् भुवनाङ्घ्रिपेन्द्रम् अहीन्द्रभोगैः अधिवीतवल्शम् चराचरौको भगवन्महीध्रम् अहीन्द्रबन्धुम् सलिलोपगूढम् किरीटसाहस्रहिरण्यशृङ्गम् आविर्भवत्कौस्तुभरत्नगर्भम् निवीतम् आम्नाय मधुव्रतश्रिया स्वकीर्तिमय्या वनमालया हरिम् सूर्येन्दुवाय्वग्न्यगमम् त्रिधामभिः परिक्रमत्प्राधनिकैर्दुरासदम् तर्ह्येव तन्नाभिसरः सरोजम् आत्मानमम्बः श्वसनम् वियच्च ददर्श देवो जगतो विधाता नातः परम् लोकविसर्गदृष्टिः सकर्मबीजम् रजसोपरक्तः प्रजासि सृक्षन् इयदेव दृष्ट्वा
अस्तौ विसर्गाभिमुखस्तमीड्यम् अव्यक्तवर्त्मनि अभिवेशितात्मा इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां तृतीयस्कन्धे अष्टमोऽध्यायः। श्रीहरये नमः। श्रीहरये नमः। श्रीहरये नमः। गोपिका जीवनस्मरणं गोविन्द गोविन्द। सद्गुरुनाथ महाराज की जय।